ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां नैयायिकानां मते नातिरात्रि इत्यस्मिन् स्थले कः कः अर्थः स्वीक्रियते चेत् कः कः दोषः भवति इति मूले दृष्टं। तत्रैव इदानीं विशेषतः व्याख्यायां यदि हि इति उभयविध अनिष्टसाधनत्वं नैसमभिव्याहारे लिङ्गर्थः प्रयोगानुरोधेन च व्यवस्था अतः न व्यभिचारः इत्याशङ्कित आशयः। यदि इति पूर्वमेवम् इतः पूर्वं ग्रन्थे मन्तव्यमासीत् नातरात्रे षोडशगृह्णाति इत्यादौ उभयथापि व्यभिचाराच्च इत्यासीत्। अतः उभयविध अनिष्टसाधनत्वं नैसमभिव्याहारे लिङ्गर्थः भवतु। तात्कालिक अनिष्टसाधनत्वं बलवदनिष्टसाधनत्वम् इत्येवं प्रयोगानुरोधेन च व्यवस्था कदाचित् एवं कदाचित् अन्यः इत्येवम् अतः न व्यभिचारः इत्येवम् अतः व्यभिचारः न भवति द्वयमपि तत्र स्वीकर्तुं शक्यते इत्येवम् अभिप्रायेण तथा अत्र आशङ्का अस्ति यदि इत्यादि तात्कालिकेति श्रमादिरूप तात्कालिक अनिष्टे इत्यर्थः। अनुष्ठानकाले श्रमादिकं भवति इति तादृशतात्कालिक अनिष्टम् इत्यर्थः। तत्र नातिरात्रे षोडशिनं गृह्णाति इति विद्युत्तरनिषेधवाक्ये तत्र निषेधार्थः इत्यस्य तादृश नातिरात्रे षोडशिनं गृह्णाति इति विद्युत्तरनिषेधवाक्ये तात्कालिक अनिष्टसाधनत्वं विध्यर्थः भवति चेत् किं स्यात् इत्येवं तस्य निरुक्तनिषेधवाक्यस्य तदा तस्य इत्यस्ति तस्य निरुक्तवाक्यस्य निरुक्तनिषेधवाक्यस्य प्रमाणान्तर इति प्रत्यक्षप्रमाणसिद्ध अर्थ अनुवादकत्वेन इत्यर्थः। प्रमाणान्तरसिद्ध अनुवादकत्वे इति प्रमाणान्तरं किं प्रत्यक्षप्रमाणसिद्ध अर्थ अनुवादक प्रत्यक्षप्रमाणादिना सिद्धः यः अर्थः श्रमादिजनकत्वम् इत्यादि तादृश अर्थ अनुवादकत्वेन इत्येवम् अनुवादकत्वेपि इत्यस्ति एवम् अनुवादकत्वं कृत्वङ्गतया इति कृत्वङ्गतया नित्यवत् करणापत्तिः इत्यस्ति तत्र उच्यते तात्कालिक अनिष्टसाधनत्वस्य नान्तरीयकत्वात् विधिवाक्यस्य वैयर्थ्यापत्तेः अपूर्वार्थबोधकविधिवाक्यापेक्षया अनुवादकनिषेधवाक्यस्य दुर्बलत्वात् समबलत्वाभावात् विधिवाक्येन इष्टसाधनत्वबोधात् बोधनात् कृत्वङ्गतया नित्यकर्मणि इव अवच्छेदकावच्छेदेन अतिरात्रे षोडशग्रहणस्य कर्तव्यत्वापत्तिः कृत्वङ्गतया नित्यवत्करणापत्तिः इत्यस्य समीचीनं व्याख्यानमुक्तम्। तात्कालिक अनिष्टसाधनत्वस्य नान्तरीयकत्वात् तात्कालिक अनिष्टसाधनत्वं निषेधार्थः इति पक्षः जायमानः अस्ति। स च नान्तरीयकः अवश्यं वारयितुं न शक्यते इत्येवमस्ति स्थितिः। अतः तादृश अनिष्टसाधनत्वस्य नान्तरीयकत्वमस्ति नाम इष्टोत्पत्तिनान्तरीयकं दुःखं तदस्ति इति तादृशनान्तरीयकत्वात् विधिवाक्यस्य वैयर्थ्यापत्तेः अतिरात्रे षोडशिनं गृह्णाति इत्यस्य वैयर्थ्यं स्यात् यदि अत्र अन्यत् किञ्चित् स्वीक्रियते अधिकं स्वीक्रियते चेत् वैयर्थ्यादिकं स्यात्। अपूर्वार्थबोधकविधिवाक्यापेक्षया निषेधवाक्यस्य दुर्बलत्वात् विधिवाक्यस्य वैयर्थ्यं नाम अतिरात्रे षोडशिनं गृह्णाति इत्यस्य वाक्यस्य व्यर्थतावारणार्थम् अत्र वस्तुतः निषेधवाक्यस्य वैयर्थ्यापत्तेः इति नाम तद् प्रमाणान्तरेण अवधार्यते इति वक्तुं शक्यते परन्तु तत्र विधिवाक्यस्य इति स्पष्टतया लिखितमस्ति। विधिवाक्यस्य कथं वैयर्थ्यम् इति चेत् यदि अतिरिक्तं किञ्चित् नान्तरीयकं इष्टोत्पत्तिनान्तरीयकपेक्षया अधिकं दुःखम् इति उच्यते विधिवाक्यस्य व्यर्थता स्यात्। अतः
इदं यत् तात्कालिकनिष्ठसाधनत्वं तत् नान्तरीकमित्येव भवता स्वीकर्यम्, अन्यथा विधिवाक्यस्य वैर्थ्यं स्यात् इत्येवमर्थः। तर्हि इदं यदि नान्तरीयकं तात्कालिकनिष्ठसाधनत्वम् इति नान्तरीयकं तर्हि वाक्यापेक्षया अनुवादकनिषेधवाक्यस्य दुर्बलत्वात् अपूर्वार्थबोधकविधिवाक्यम् अतिरात्रे षोडशिनं गृह्णाति इति। अपूर्वार्थो नाम प्रमाणान्तरेण अनवधारितः अर्थः, तद्बोधकः विधि अतिरात्रे षोडशिनं गृह्णाति इति विधिवाक्यं। तदपेक्षया अनुवादकनिषेधवाक्यस्य दुर्बलत्वात् नातिरात्रे षोडशिनं गृह्णाति इति नान्तरीयकदुःखजनकत्वमेव बोधयति। इदञ्च प्रत्यक्षप्रमाणेन सिद्धम्, अतः दुर्बलं जातम्। अतः समबलत्वाभावात् एकं नूतनविषयबोधकमस्ति, परञ्च प्राप्तार्थबोधकमस्ति। तयोर्मध्ये नूतनविषयबोधकस्य अपूर्वार्थबोधकस्यैव प्राबल्यम् इत्येवम्। समबलत्वाभावात् विधिवाक्येन इष्टसाधनत्वबोधनात् तत्र पुनः विधिवाक्यम् इति वर्तते। विधिवाक्यमस्ति अतिरात्रे षोडशिनं गृह्णाति इति। तेन इष्टसाधनत्वस्य तत्र बोधो जायते इति कृत्वा क्रत्वङ्गतया नित्यकर्मणि इव अवच्छेदकावच्छेदेन अतिरात्रे षोडशिग्रहणस्य कर्तव्यत्वापत्तिः। यथा क्रत्वङ्गतया नित्यकर्मणि समित् प्रयाजादिकम् अनुष्ठीयते, तद्वत् इदमपि क्रत्वङ्गतया नियततया अनुष्ठेयम् इत्येवम्। तत्र नित्यकर्मणि यथा क्रत्वङ्गतया अनुष्ठीयते इत्यस्य अयमभिप्रायः। सामान्यतः अतिरात्रः अनुष्ठीयते चेत् षोडशिग्रहणं नियततया भवत्येव, न तु किञ्चित् फलाधिक्यं मनसि निधाय। अन्ततो गत्वा अतिरात्रे षोडशिग्रहणम् अनुष्ठीयते चेत् फलाधिक्यमस्ति इत्युन्नीयते अग्रे गत्वा। अतः तादृशफलाधिक्य अपेक्षाभावदशायामपि तादृश इत्येवं। यदि फलाधिक्यं नापेक्षते षोडशिग्रहणं न क्रियते चेदपि चलति। अतः तद् नित्यकर्म इत्यनेन सामान्यतः फलाधिक्यं यदि अपेक्षितं नास्ति, यावत् तस्य फलमस्ति तावत् भवतु, अधिकं फलमिति अपेक्षितं नास्ति इति, अतः तत्र नित्यकर्म इति शब्दप्रयोगः कृतः। अतः विधिवाक्येन इष्टसाधनत्वबोधः अस्ति इति कृत्वा क्रत्वङ्गतया नित्यकर्मणि इव अवच्छेदकावच्छेदेन अतिरात्रे षोडशिग्रहणस्य कर्तव्यता। सर्वदा षोडशिग्रहणं कर्तव्यम्। अतिरात्रः अस्ति चेत् षोडशिग्रहणं भवत्येव, अत एव अवच्छेदकावच्छेदेन। यत्र यत्र अतिरात्रत्वं तत्र सर्वत्रापि षोडशिग्रहणम् अङ्गत्वेन वर्तते एव। षोडशिग्रहणाङ्गकत्वं यत्र यत्र अतिरात्रत्वं तत्र षोडशिग्रहण अङ्गित्वम् अपेक्षते। क्वचिदपि व्यापकत्वम् एवम् उक्तं भवति। क्वचिदपि षोडशिग्रहणत्वाभावाधिकरणे अतिरात्रत्वमस्ति इति वक्तुं न शक्यते इति। एवं व्याप्तिः तत्र अभिप्रेता अस्ति, अतः कर्तव्यत्वापत्तिः। अस्तु कुर्मः इति वक्तुं न शक्यते, न चेष्टापत्तिः। षोडशिग्रहणाग्रहणयोः प्रयोगभेदेन इष्टत्वात् इति भावः। तत्र विकल्पः इष्यते। कदाचित् फलाधिक्यं भवति, षोडशिग्रहणं कर्तव्यं। फलाधिक्यं नापेक्षते, षोडशिग्रहणं न क्रियते चेदपि चलति इत्येवम्। अन्यथा सिद्धिरस्ति इत्येवम्। अतः प्रयोगभेदेन उभयमपि इष्टमेव अस्ति। अतः इष्टापत्तिः इति वक्तुं न शक्यते। नातिरात्रे षोडशिनिमित्यस्य क्रत्वर्थत्वसिद्धान्तं मनसि निधानाः क्रतुगते इति। तत्र पूर्वं तावत् नरकादिरूपकालान्तरभावि अनिष्टसाधनत्वम् इत्येवम् उक्तं। सः पक्षः इदानीम् अत्र नानीयते। नरकरूपकालान्तरभावि अनिष्टजनकत्वम् इति पक्षः दूषणकाले नैव आनीतः अस्ति। किमर्थम्? क्रतुगतवैगुण्यरूप अनिष्टसाधनत्वम् इति किमर्थम् उक्तम् इति चेत्, नातिरात्रे षोडशिनं गृह्णाति इति वाक्यं प्रकरणे वर्तते। प्रकरणे श्रुतस्य वाक्यस्य सतिसम्भवे यदि प्रकरणेन सह सम्बन्धः कल्पयितुं शक्यते तर्हि तस्य क्रत्वर्थनिषेधः एव अयम् इति वक्तव्यं। तस्य नाम तादृशनिषेधवाक्यं क्रत्वर्थनिषेधः इत्येव वक्तव्यम्। अतः अस्य निषेधस्य क्रत्वर्थत्वसिद्धान्तं मनसि निधायाः। अन्यथा पूर्वं दूषणकाले उभयथापि व्यभिचारः इत्यस्मिन् काले नरकादिरूपकालान्तरभावि अनिष्टजनकत्वमिति आसीत्। तदनुक्त्वा क्रतुगतवैगुण्यरूप अनिष्टसाधनत्वमिति कोटिः किमर्थमानीयते इति चेत् तस्य
व्याकरणे पाठः अस्ति इति कृत्वा किं स्यात् नियततया क्रत्वं गत्वमेव इष्यते न तु पुरुषार्थत्वम् इत्येवम् अयं निषेधः क्रत्वर्थनिषेधः इत्येवम् क्रत्वर्थनिषेधस्थले क्रतुगतवैगुण्य आपादकत्वं भवति इत्येवम् अतः क्रतुगतवैगुण्यसम्पादकत्वमेव तादृश अनिष्टसाधनत्वमेव तत्र भवतु तादृशनिषेधार्थः भवतु इति अयं पक्षः आनीतः तदनुगुणं दृष्टान्तमः नानृतं वदेत् इतिवत् इति नानृतं वदेत् इतिवत् इति दृष्टान्तः दत्तः तदनुगुणं नाम क्रत्वर्थनिषेधः अनृतमुच्यते चेत् वैगुण्यं भवति इत्येव निराकरोति तदेति तदा एकस्यैव क्रतु साद्गुण्यवैगुण्यजनकत्वविरोधः इत्येवमस्ति निरुक्तार्थस्वीकारे तदा नाम निरुक्तार्थस्वीकारे इत्यर्थः एकस्यैव षोडशग्रहणस्य एकस्यैव एकः एव पदार्थः वैगुण्यं साद्गुण्यम् उभयमपि जनयति क्रतुगतसाद्गुण्येति अतिरात्रे षोडशिनं गृह्णाति इति विधिः तस्य क्रतुसाद्गुण्यहेतुत्वं बोधयति तस्य विधि तस्य नाम षोडशिग्रहणस्य क्रतुसाद्गुण्यहेतुत्वं बोधयति तस्यैव नातिरात्रे इति निषेधः क्रतोर्वैगुण्यहेतुत्वं बोधयति तस्यैव नाम षोडशिग्रहणस्यैव नातिरात्रे इति निषेधः अतिरात्रे षोडशं न गृह्णाति इत्यादि निषेधः किं करोति वैगुण्यहेतुत्वं बोधयति इत्येवम् अतः साद्गुण्यवैगुण्यादिबोधकत्वमस्ति इति कृत्वा दोषः भवति इति अतः क्रतु बोधयति अतः एकस्यैव क्रतुसाद्गुण्यवैगुण्यजनकत्वविरोधः स्पष्टः इति भावः निरुक्तदोषं परिहर्तुं शङ्कते अथेति अथ विरोधपरिहारार्थं वैगुण्यापेक्षया साद्गुण्याधिक्यं कल्प्येत इत्येवं विरोधपरिहारः एवं कर्तुं शक्यते किल वैगुण्यापेक्षया नातिरात्रे इति निषेधवाक्यावगतवैगुण्यापेक्षया नातिरात्रे षोडशिनं गृह्णाति इत्यनेन निषेधवाक्येन अवधारितं यद् वैगुण्यं तदपेक्षया अतिरात्रे षोडशिनं गृह्णाति इत्यनेन वाक्येन कल्प्यमानं यदस्ति तस्य किं भवतु अधिकं भवतु अतः निषेधवाक्यावगतवैगुण्यापेक्षया साद्गुण्याधिक्यम् अतिरात्रे षोडशिग्रहणात् तत्त्वम् अतिरात्रे षोडशिग्रहणात् साद्गुण्याधिक्यं भवतु इत्येवम् अतिरात्रे षोडशिनं गृह्णाति इति वाक्यानुरोधेन यः अतिरात्रे षोडशिग्रहणरूपपदार्थः अस्ति तस्मात् साद्गुण्याधिक्यं भवतु इति चेत् अत्रापि पूर्वोक्तदोषः एव आपतति इत्याह वैगुण्यस्यापि नान्तरीयकत्वान् नित्यवत्करणापत्तिरिति अयमेव पूर्वोक्तः दोषः अत्रापि भवति इत्येवं नित्यवत्करणमेव आपद्येत इति भावः मीमांसकमते अनुपपत्त्यभाववर्णनम् मीमांसकमते अनुपपत्तिर्नास्ति इति वक्तव्यं भवति तदत्र इदानीं निरूप्यते सिद्धान्ते दोषो नास्ति इति वक्तव्यमस्ति अस्मन्मते तु वक्ष्यमाणरीत्या प्रवृत्त्यभावप्रयोजक प्रवृत्तिसामग्रीविघटनाय षोडशिग्रहणाभावेऽपि इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यनुमितेरेव तत्र संसर्गघटकतया उक्तविध अनुमित्या प्रवृत्त्यभावोपपत्तौ तत्र अनिष्टसाधनत्व अननुमानात् इत्येवम् मीमांसकमते दोषो नास्ति इति इदानीं वक्तव्यम् अस्मन्मते तु मीमांसकानां मते पूर्वोक्तः दोषो नास्ति कथं वक्ष्यमाणरीत्या प्रवृत्त्यभावप्रयोजक प्रवृत्तिसामग्रीविघटनाय इत्येवम् अग्रे तत्र निरूप्यते तत्र षोडशिग्रहणं क्रियते चेत् अतिरात्रोपकारः भवति इति सामान्यतः उन्नीयते अनन्तरं नातिरात्रे षोडशिनं गृह्णाति इति वाक्यमस्ति इति कृत्वा
अतिरात्रे षोडशिग्रहणं त्यक्त्वा यानि इतराणि अङ्गानि तैरेव अतिरात्रोपकारः भवति इति उन्नीयते। तर्हि षोडशिग्रहणस्य अतिरात्रे किं जातम्? अन्यथा सिद्धत्वं जातम् इत्येवम् अग्रे निरूप्यते। तादृश क्रतुमहोपकारसिद्धिः इतराङ्गैरेव क्रतुमहोपकारसिद्धिर्भवति इत्यग्रे निरूप्यते। तदंशमादाय अत्र उक्तम् वक्ष्यमाणरीत्या प्रवृत्त्यभावप्रयोजक प्रवृत्तिसामग्री विघटनम्। प्रवृत्त्यभावप्रयोजकं यत् प्रवृत्तिसामग्री विघटनं तदर्थं तादृशविघटनाय षोडशिग्रहणाभावेपि। इदानीं प्रवृत्त्यभावः सम्पादनीयः, निषेधः अस्ति, सर्वेणापि निषेधेन निवृत्तिः सम्पादनीया। निवृत्तिः प्रवृत्त्यभावः एकः एव, निवृत्तिः सम्पादनीया अस्ति, नाम प्रवृत्त्यभावः सम्पादनीयः। निषेधस्य किं तात्पर्यं? निवृत्तौ तात्पर्यं भवति विशेषतः। तादृशनिवृत्तिः सम्पादनीया चेत् प्रवृत्तिसामग्र्याः विघटनमपेक्षते। प्रवृत्तिसामग्र्याः यदि विघटनं भवति तर्हि प्रवृत्त्यभावः सम्भाव्यते, निवृत्तिः सम्भाव्यते इत्येवमर्थः। तस्मात् प्रवृत्त्यभावस्य प्रयोजकं यत् प्रवृत्तिसामग्री विघटनं। प्रवृत्त्याः या सामग्री अस्ति इष्टसाधनत्वज्ञानादि घटिता सामग्री, तदपि कीदृशम् इष्टसाधनत्वम् इति चेत् अप्रामाण्यज्ञान अनास्कन्दित इष्टसाधनत्वम् इत्यादिकं ज्ञानं तावत् तत्र अपेक्षते। तादृश किञ्च अनन्यथा सिद्धत्वादिज्ञानमपि अपेक्षते। एतद् इत्येवं प्रवृत्तिः नाम सामान्यतः यदंशे प्रवृत्तिर्भवति तत् फलजनने अनन्यथा सिद्धः अस्ति इत्येवमपि ज्ञानं सामान्यतः अपेक्षते। तादृशप्रवृत्तिसामग्र्याः यदि विघटनं भवति तर्हि प्रवृत्त्यभावः प्रयुक्तो भवति। अत एव उक्तं प्रवृत्त्यभावस्य प्रयोजकीभूतं यत् प्रवृत्तिसामग्री विघटनं तादृशविघटनार्थं षोडशिग्रहण अभावेपि, षोडशिग्रहणस्य यः अभावः तादृश अभावेपि इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यनुमितेः एव तत्र संसर्गघटकतया। षोडशिग्रहणाभावे अस्माभिः किं स्वीक्रियते? इतराङ्गैरेव षोडशिग्रहणं त्यक्त्वा अन्यानि यानि अङ्गानि वर्तन्ते, उक्थ्यादिग्रहणं वा भवतु, आग्रेणादिग्रहणम् इति वा, एतत् दीक्षणीया प्रायणीयाद्यनुष्ठानम् उपसदाद्यनुष्ठानम् इत्येवम् इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यनुमितेः। स्तोत्रशस्त्रादिकमपि इतराङ्गपदेन स्वीकर्तव्यं। तैरेव क्रतुमहोपकारसिद्ध्यनुमितिः। इतराङ्गैरेव नाम षोडशिग्रहणातिरिक्त अङ्गैरेव अस्य क्रतोः महान् उपकारः जायते। महान् उपकारः इत्यनेन फलजनने यादृशी योग्यता यागस्य अपेक्षते तादृशी योग्यता फलजननाय समर्था या योग्यता नाम इति तादृशी या योग्यता, तादृशयोग्यता सम्पादकत्वम् इतराङ्गाणाम् एव वर्तते इत्येवम्। इतराङ्गैरेव इत्यनेन अन्यस्य अपेक्षा नास्ति, एतावती एव तत्र सामग्री इत्येवम्। इतराङ्गैरेव क्रतुमहोपकारसिद्धिः भवति इत्यनुमीयते। तादृश अनुमितेरेव तत्र संसर्गघटकत्वमपि स्वीक्रियते इत्येवं। तत्र नाम तादृशविध्यर्थः नाम तादृशलिङ्गर्थः कृतौ यदा अन्वेति तत्काले संसर्गः कश्चन वक्तव्यो भवति। तादृशसंसर्गस्थले एतादृशी अनुमितिः अस्माभिः प्रवेश्यते एवमर्थः। सामान्यतः स्वविषयक तत्र स्वं निवर्तना भवति। स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयुक्त अभावप्रतियोगित्वम् इत्येवम् अग्रे वक्ष्यते। तत्र तादृश प्रवृत्त्यभावकालीन इत्यादि उच्यते अग्रे गत्वा। सामान्यतः मया उक्तं तादृशस्वविषयकज्ञानविशेषजन्य अनुमितिप्रयुक्त अभावप्रतियोगित्वं। स्वं निवर्तनाज्ञानं स्वविषयकज्ञानविशेषः न स्वं निवर्तना स्वविषयकज्ञानविशेषः अयमस्मान् निवर्ततामित्यादि आकार तत्र हेतुर्यः वर्तते हेतुज्ञानं व्याप्त्यादिज्ञानं तज्जन्या अनुमितिः इतराङ्गैरेव क्रतुमहोपकारसिद्धिविषयिणी अनुमितिः तत्प्रयुक्त इतराङ्गैरेव भवति इति यदि ज्ञातम् अन्यथा सिद्धत्वं ज्ञातम्। इतराङ्गैरेव भवति इत्यस्य कः अर्थः? अन्यथा सिद्धिज्ञानमस्ति।
षोडशिग्रहणम् अन्यथा सिद्धमिति ज्ञानम्। तादृशज्ञानवशात् प्रवृत्तिसामग्र्याः विघटनं क्रियते। सम्यगस्ति। प्रवृत्तिसामग्री इष्टसाधनत्वादि घटिता, तर्हि अत्र एतद् अभावेपि यदि सिद्ध्यति इति भवति तर्हि तत्र एतद् इष्टं साधयति इति यत्पूर्वम् अवधारितं तद् इष्टं न साधयति इत्येवं जातम्। अतः तादृश इष्टसाधनत्वस्य भङ्गः सम्पादितः। तद्वारा अत्र किम् अनुमातुं शक्यते, किं प्रयुज्यते, प्रवृत्त्यभावः प्रयुक्तो भवति इत्येवं। तादृश अनुमितिप्रयुक्तः यः अभावः प्रवृत्त्यभावः तत् प्रतियोगित्वं षोडशिग्रहणे वर्तते इत्येवं रीत्या षोडशिग्रहणस्य तादृश संसर्गघटकत्वम् अस्याः अनुमितेः अस्माभिः स्वीक्रियते। आरम्भे अस्माभिः एवम् अनुमितिः दृष्टा अस्ति। षोडशिग्रहणम् अतिरात्रोपकारजनकं प्रवर्तनाविषयत्वादिति प्रथमतः। अनन्तरं षोडशिग्रहणं फलबाहुल्यजनक उपकारजनकम् अभ्युनज इदं नास्ति। षोडशिग्रहणम् अतिरात्र अनुपकारकं निवर्तनाविषयत्वा इत्यादि एतदपेक्षया अतिरात्र अपूर्वसाधनीभूतषोडशिग्रहणजन्य उपकारः षोडशिग्रहणभिन्न इतराङ्गजन्यः षोडशिग्रहण अजन्यत्वे सति उपकारत्वात् इत्येवम्। अतिरात्र अपूर्वसाधनीभूतः यः षोडशिग्रहणजन्य उपकारः, नाम अतिरात्र अपूर्वसाधनार्थं विद्यमानः यः षोडशिग्रहणजन्यत्वेन उपलक्षितः यः उपकारः सः षोडशिग्रहणभिन्न इतराङ्गजन्यः। अत्र षोडशिग्रहणजन्य उपकारः षोडशिग्रहणभिन्न इतराङ्गजन्यः इति कथमुच्यते इत्यादि तत्र न अतिरात्र अपूर्वसाधनीभूतः यः उपकारः इत्येतावदेव इत्येव तत्र अलम्। अस्तु, षोडशिग्रहणभिन्न इतराङ्गजन्यः षोडशिग्रहणं त्यक्त्वा इतरैरेव अङ्गैर्जायते, यतोहि षोडशिग्रहण अजन्यत्वे सति षोडशिग्रहणमित्यत्र अपेक्षितं नास्ति। अस्तु, षोडशिग्रहण अजन्यत्वे सति प्रधानोपकारकत्वात् इत्येवं रीत्या अत्र अस्माभिः स्थलं दृष्टमासीत्। इतराङ्गजन्यत्व अनुमितिर्नाम इयमनुमितिः, इतराङ्गैरेव कर्तुमहोपकारसिद्ध्यनुमितिर्नाम एतादृशी अनुमितिः वर्तते इत्येवं। तादृश अनुमितिवशात् अस्माभिः प्रवृत्त्यभावसं, यतोहि प्रवृत्तिसामग्र्याः विघटनं क्रियते, इतराङ्गैरेव जायते चेत् इष्टसाधनत्वम् अतिरात्रोपकारकत्वम् अस्य नास्ति इत्येवं वक्तुं शक्यते। अतिरात्रोपकारकत्वं नास्ति इत्यस्य अयम् अभिप्रायः तादृश अपेक्षितं नास्ति, अन्यथा सिद्धत्वज्ञानं भवति। तस्मात् तत्र एतत् स्वीक्रियते, किमिति प्रवृत्त्यभावः प्रयुक्तो भवति। तादृश अभावप्रतियोगित्वं प्रवृत्तौ अस्ति इति कृत्वा संसर्गः एवं रीत्या निरूपयितुं शक्यते इत्यम्। अतः संसर्गघटकतया उक्तविध अनुमित्या प्रवृत्त्यभावोपपत्तौ, उक्तविध अनुमितिः इतराङ्गैरेव कर्तुमहोपकारसिद्ध्यनुमितिः, तादृश अनुमित्या एव प्रवृत्त्यभावः उपपादयितुं शक्यते इति कृत्वा तत्र अनिष्टसाधनत्व अननुमानात् तादृशषोडशिग्रहणस्थले नातरात्रे षोडशिगृह्णाति इति निषेधस्थले अनिष्टसाधनत्वस्य अनुमानं न भवति, अनिष्टसाधनत्वं नानुमीयते। अतः अस्मन्मते विरोधः एव नास्ति इत्येवम्। अत एव विद्युत्तरनिषेधे सर्वत्र विधिप्रमित इष्टसाधनत्व अभावस्यैव बोधनात्। अत एव यस्मात् अनिष्टसाधनत्वस्य अनुमानं नापेक्षते, एतादृशी अस्माभिः स्थितिः तत्र निरूपिता। एतादृशी स्थितिर्नाम निवृत्तिः सम्पादनीया। निवृत्तिः कथं सम्पादयितुं, विद्युत्तरनिषेधस्थले कथं सम्पादयितुं शक्यते? अनिष्टसाधनत्वं बोधयित्वैव निवृत्तिः सम्पादनीया इति नास्ति। अनिष्टसाधनत्वं बुध्यते चेत् ईषद्विरोधः सम्पादनीयः स्यात् किल। असतिबाधके बाधाभावेनैव उपपत्तिः कर्तुं शक्यते, बाधः न कर्तव्यः। तर्हि इष्टसाधनत्वम् अनिष्टसाधनत्वानयोः किमर्थं तथा एकस्यैव पदार्थस्य उभयजनकत्वम् इत्याद्यङ्गीकार्यं बाधाभावेन उपपादयितुं शक्यते किल। कथं बाधाभावेन उपपत्तिः इति चेत् इतराङ्गैरेव कर्तुमहोपकारसिद्धिर्भवति इत्यनुमीयतां, तावदेव उपपत्तिरस्ति। अतः अनिष्टजनकत्वं न कल्पनीयमिति पूर्वमुक्तम्। अत एव विद्युत्तरनिषेधे सर्वत्र विधिप्रमित इष्टसाधनत्व अभावस्यैव बोधना। विधिप्रमितं यदिष्टसाधनत्वं प्रथमतः विधिः प्रवर्तते तदुत्तरकाले निषेधः। अतः प्रथमप्रमितं यदिष्टसाधनत्वं
तथा नास्ति। यादृशमिष्टसाधनत्वम् अस्माभिरवधारितं तादृश इष्टसाधनत्वं नास्ति इत्यवगम्यते तावदेव। अतः विधिप्रमित इष्टसाधनत्वं यत् तथा नास्ति। इतराङ्गैरेव जायते चेत् तादृश इष्टसाधनत्वं नास्ति। द्वयोः वैदिकत्वे प्रयोगभेदेन प्रामाण्योपपत्तौ। तर्हि अत्र पूर्वं यद् प्रमितम् इष्टसाधनत्वं तर्हि इदानीम् अभावः बोध्यते। तत् कथम् इति चेत् इष्टसाधनत्वं तु अस्ति एव, परन्तु इष्टम् इति फलाधिक्यं स्वीक्रियते। फलाधिक्यरूप इष्टसाधनत्वं तु न तिरस्कृतम्, अपि तु अतिरात्रोपकारकत्वेन यदवधारितं तत्तु तिरस्क्रियते इत्येवम्। अतः तादृश इष्टसाधनत्व अतिरात्ररूप उपकारजनकत्व इष्टसाधनत्वाभावः तत्र बोध्यते इत्येवम्। अतः पूर्वं यदुक्तं वेदोत्थज्ञानस्य भ्रमत्व अनुपपत्तिः इति। अहं किमर्थम् उक्तवान् एवं, यदि विधिकाले अतिरात्रे षोडशिनं गृह्णाति इत्यस्मिन् स्थले इष्टसाधनत्वं यद् अवधारितं षोडशिग्रहणम् अतिरात्र उपकारकं नाम इत्यादि अतिरात्रोपकारकम् अतिरात्रे अयं प्रवर्तताम् इत्याकारक आप्त तादृश प्रतारणाद्यजन्यहिताहितोपदेशजनकनिष्ठ इच्छा तादृश अलौकिकः यः धर्मः प्रेरणा अलौकिकप्रेरणाविषयीभूतकृतिविषयत्वात् इत्यनुमानेन अतिरात्रोपकारकत्वं साधितं। तर्हि अत्र अतिरात्रोपकारकत्वाभावः साध्यते चेत् विधिप्रमितं यज्ञानं तद् भ्रमात्मकं भवति। विद्युत्थज्ञानस्य वेदोत्थज्ञानस्य भ्रमत्वं नोपपद्यते इति भवता उक्तं किल। तर्हि इदानीं भ्रमः एव भवता निरूप्यमाणः अस्ति। पूर्वोक्तस्य विधि प्रमितानुमितेः भ्रमत्वमेव भवता इदानीं पुनः सम्पाद्यते निषेधेन इति चेत् न। तत्र अतिरात्रे उपकारकत्वम् इत्यादौ अतिरात्रोपकारकत्वम् इत्यत्र फलाधिक्यं तत्र विवक्षितं। तत्काले न भासते, यतोहि एतद् विरोधपरिहारार्थम् उत्तरकाले गम्यते किल। अतः वस्तुतः अनुमितेर्भ्रमः इति न। तत्र फलाधिक्यरूप अतिरात्रोपकारकत्वजनकत्वम् अस्ति एव। फलाधिक्यसम्पादकः यः अतिरात्रः तादृश अतिरात्रस्य यः उपकारः अपेक्षते तज्जनकत्वं तु अस्ति एव। अतः विधिप्रमितस्य ज्ञानस्य भ्रमत्वं न अस्माभिरापाद्यमानमस्ति, तदापादयितुं नैव शक्यते। अपि तु यत् तत्र अस्माकम् अज्ञानवशात् अतिरात्रोपकारकत्वमिति यज्ञातं तदंशस्य बाधातः एव इष्टसाधनत्वाभावस्यैव बोधनात्। द्वयोः वैदिकत्वे प्रयोगभेदेन प्रामाण्योपपत्तावपि। इदानीम् उभयमपि वैदिकम्। अतिरात्रे षोडशिनं गृह्णाति अतिरात्रे उभयमपि वैदिकं। तस्मात् प्रयोगभेदेन प्रामाण्यम् वैदिकत्वादेव प्रामाण्यम् उपपादनीयं। कथम् उपपाद्यते? प्रयोगभेदेन। कस्मिंश्चित् प्रयोगे षोडशग्रहणं कस्मिंश्चित् प्रयोगे न क्रियते। तत्र कदाचिदेवं प्रश्नस्य प्रयोगभेदेन इत्यपि कथम् आदौ ये विधृताः पक्षाः त इमे सर्वदा स्मृताः इति वर्तते। प्रथमप्रयोगे विकल्पः यत्किञ्च स्वीकर्तुं शक्यते। तर्हि आदौ कश्चित् पक्षः स्वीकृतश्चेत् सर्वदा स एव पक्षः अपेक्षते। आदौ ये विधृताः पक्षाः त इमे सर्वदा स्मृताः। तर्हि अत्र प्रयोगभेदेन इति कथं वक्तुं शक्यते इति चेत् तत्र एवं द्वेधा चिन्तयामः। एकं तत्तत् पुरुषभेदेन प्रयोगभेदः भवति। कश्चित् पुरुषः अतिरात्र अनुष्ठानं करोति, सः प्रयोगः अन्यः। अपरः पुरुषः अतिरात्रप्रयोग अनुतिष्ठति, सः प्रयोगः अन्यः। इदानीं चैत्रस्य अतिरात्रप्रयोगे षोडशिग्रहणमस्ति, मैत्रस्य अतिरात्रप्रयोगे षोडशिग्रहणं नास्ति इत्येवं प्रयोगभेदेन प्रामाण्योपपत्तिरस्ति। चैत्रः सर्वदा षोडशिग्रहणं करोति, मैत्रः सर्वदा न करोति। अतः तादृशवाक्येन सह विरोधो नास्ति। तादृशवाक्येन नाम आदौ ये विधृताः पक्षाः त इमे सर्वदा स्मृताः इत्यनेन वाक्येन सह विरोधः वारयितुं शक्यते इति वा भवति। अथवा यत्र तुल्यद्वारेण दृष्टार्थत्वात् तुल्यरूप उपकारद्वारा येषां तत्र विरोधः वर्तते, येषां विरोधो नाम येषां विकल्पः अस्ति। तुल्य उपकारजननद्वारा येषां तत्र विकल्पः। कः अर्थः इति चेत् व्रीहियवयोः यः विकल्पः सः तुल्योपकारद्वारा। व्रीहिणापि पुरोडाशनिष्पादनद्वारा यागे उपकारः क्रियते,
यवेनापि पुरोडाशनिष्पादनद्वारैव यागे उपकारः क्रियते इति तुल्योपकारद्वारा दृष्टार्थत्वात् विकल्पः इत्येवमस्ति। दृष्टार्थत्वादित्यपेक्षा नास्ति, विकल्पः इत्यस्ति। तुल्योपकारद्वारा विकल्पः। तत्र तावत् अयं नियमः प्रवर्तयितुं शक्यते। कः? आदौ ये विधृताः पक्षाः त इमे सर्वदा स्मृताः इत्येवम्। परन्तु तद्वदत्र नास्ति। किमर्थं? यदि षोडशिग्रहणम् अतिरात्र अनुपकारकम् इत्येव स्यात्, न कश्चित् पुरुषः, प्रेक्षावान् पुरुषः तादृश अर्थ अनुष्ठाने प्रवर्तेत, षोडशिग्रहणस्य अनुष्ठाने प्रवर्तेत, न कश्चित् प्रवर्तेत इत्यर्थः। किमर्थं? तद्विनैव सिद्ध्यति। कश्चित् पुरुषः अन्यथा सिद्धं पदार्थमादाय कार्यनिष्पादने प्रयतते वा? नैव। अयम् अन्यथा सिद्धः इति ज्ञातं चेत् पुनः तादृशकार्यनिष्पादने सः अन्यथा सिद्धं पदार्थं सामग्र्यां नैव सम्पादयति, प्रेक्षावान् पुरुषः नैव सम्पादयति। तर्हि अत्रापि इतराङ्गैरेव क्रतुमहोपकारसिद्धिः इति यदि उन्नीतम्, अस्य कः अर्थः? रासभं विनैव कपालादिनैव घटः उत्पद्यते, अवश्य नियतपूर्ववृत्तिभिरेव कार्यसम्भवे इत्येव। इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यति, अवश्य नियतपूर्ववृत्तिकार्यकपालादिः तैरेव घटः सम्भवति चेत् तर्हि अस्य रासभस्य अन्यथा सिद्धत्वं ताद्वत् अयमपि षोडशिग्रहणपदार्थोऽपि अन्यथा सिद्धो जातः। प्रेक्षावान् पुरुषः अन्यथा सिद्धं पदार्थम् आदाय कदाचिदपि कार्यनिष्पादने प्रवृत्तो न भवति। सामग्र्यां घटसम्पादनमेव न क्रियते तस्य अन्यथा सिद्धस्य पदार्थस्य। अतः कदाचिदपि अतिरात्रे षोडशिग्रहणे प्रवृत्तिर्न स्यात्, विधेः व्यर्थतापद्येत। अतः किं स्वीक्रियते? फलाधिक्यं स्वीक्रियते। षोडशिग्रहणं क्रियते चेत् तज्जन्य उपकारद्वारा अतिरात्रेण ईषत् फले आधिक्यं भवति, फले वैलक्षण्यं भवति इत्येवं कल्प्यते। अतः षोडशिग्रहणस्य यादृशोपकारद्वारा अतिरात्रसम्बन्धः, तादृशोपकारः द्वारैव षोडशिग्रहणाभावस्य अतिरात्रेण सह सम्बन्धो नास्ति इत्यागतम्। सम्बन्धे वैलक्षण्यं जातम्। तस्मात् अत्र पुरुषभेदेन प्रयोगभेदः वक्तव्यः इति नास्ति, एकपुरुषमादायापि प्रयोगभेदः वक्तुं शक्यते। कदाचित् कस्यचित् पुरुषस्य फलाधिक्यं न अभिप्रेतम् इति कृत्वा सः षोडशिग्रहणं न उपादत्ते, षोडशिग्रहणं विनैव सः यागस्य अतिरात्रस्य अनुष्ठानं करोति। यदा तु पुरुषस्य कालान्तरे स एव पुरुषः संवत्सरादनन्तरम् अतिरात्रम् अनुतिष्ठति, तत्काले तस्य एवं भाति मम इदानीं फलाधिक्यम् अपेक्षते इति यदि भाति, तर्हि सः पुनः षोडशिग्रहणं कर्तुमपि प्रभवति। यतोहि तत्र तुल्यः उपकारो नास्ति। आदौ ये विधृताः पक्षाः त इमे सर्वदा स्मृताः इति क्व प्रवर्तते इति चेत्, दृष्टद्वारा यत्र उपकारः, नाम तुल्य उपकारद्वारा यत्र विकल्पः, तस्मिन् स्थले तत् स्वीक्रियते। अत्र तुल्यः उपकारो नास्ति इति कृत्वा यजमानभेदेन प्रयोगभेदः इत्यादि वक्तव्यस्य अपेक्षा नास्ति। स्वारसिकः यः प्रयोगभेदः, यजमानेन प्रयोगभेदो वा भवतु, एकः एव यजमानः कालभेदेन पुनः पुनः यदा अनुष्ठानं करोति तादृशः प्रयोगभेदो वा भवतु, सर्वथापि द्वयोः वाक्ययोः प्रयोगभेदमादाय प्रामाण्यमुपपादयितुं शक्यते एव इत्यभिप्रायः। अतः तादृशप्रयोगभेदेन प्रामाण्य उपपत्तावपि इति। यद्यपि वैदिकत्वे प्रामाण्योपपत्तिः सम्भाव्यते, परन्तु लौकिकस्थले न सम्भाव्यते। तद् उच्यते श्रौतविधिविरोधे लौकिकवाक्यस्य अप्रामाण्यं नानुपपन्नम्। श्रौतविधिः वर्तते, ज्योतिष्ठोमेन स्वर्गकामो यजेति इति श्रौतः विधिः। तत्र इष्टसाधनत्वम् अनुमितमस्ति। तर्हि इदानीं लौकिकः कश्चित् पुरुषः आगत्य ज्योतिष्ठोमेन न यजेत इत्येवं किञ्चित् वदति, तर्हि तस्य लौकिकस्य वाक्यस्य अप्रामाण्यम् इष्यते एव। यतोहि विध्युत्तरनिषेधः तत्र न यजेत इति वक्तव्ये ज्योतिष्ठोमेन यजेत इति तु ज्ञातव्यं। ज्योतिष्ठोमयागः कदाचिदस्ति इत्येवं किञ्चित् ज्ञातव्यं भवति। प्रतियोगिनः प्रसिद्धिरपेक्षते। सा च प्रसिद्धिः विधिवशात् भवति। अतः न यजेत इति निषेधः विध्युत्तरनिषेधः सञ्जातः। सम्यगस्ति। अतिरात्रे षोडशं गृह्णाति इति वज्जातम्। तत्र विध्युत्तरनिषेधस्थले इतराङ्गैरेव क्रतुमहोपकारसिद्धिः इति वक्तव्यं। तद्वत् अत्रापि किं वक्तव्यं? ज्योतिष्ठोपातिरिक्तेनैव स्वर्गः भवति इति वक्तव्यं। परन्तु तथा
न शक्यते किमर्थं तत्र श्रौतविधिना उक्तः अंशः लौकिकेन वाक्येन अन्यथा यत्तुं न शक्यते नातिरात्रे इति तु वैदिकमेव वाक्यमासीत् अतः अन्यथा कृतमासीत् परन्तु अत्र लौकिकवाक्येन तस्य अन्यथाकरणं न भवति इति कृत्वा प्रामाण्यं सुतराम् उपपद्यते न अनुपपन्नम् उपपन्नमेव भवति इत्यभिप्रायः अतः मीमांसकमते अत्र अनुपपत्तिर्नास्त्येव इत्येवं दोषः नास्ति इत्यंशः तत्र निरूपितः अस्ति तदुत्तरकाले व्याख्यानमस्ति अग्रिमकक्षायां भवतु नमस्कारः